वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते सर्वेभ्यः सर्वाभ्यश्च स्वागतं सुस्वागतं व्याहरामि। एतत् प्रथमं पत्रं भवति। पाठ्यविषयः लघुशब्देन्दुशेखरग्रन्थस्य संज्ञाप्रकरणम्। आदौ अयुण् इति सूत्रार्थविचारः विधीयते। अस्य पाठस्य मुख्याः अंशाः इत्थं भवति। अयुण् सूत्रस्य संज्ञासूत्रत्वम्, अयुण् इत्यत्र कथं संध्यभावः, संध्यभाव विषये कयटस्य मतं, वर्णेभ्यः विभक्ति उत्पत्तिः कथं न भवति, वर्णेभ्यः कारप्रत्ययः कथं न भवति इति पाठ्यांशाः भवन्ति। सूत्रशब्दस्य अनेकाः व्युत्पत्तयः सन्ति। सूच्यते इति सूत्रम, सूत्रधातुः अच् प्रत्यये अथवा घञ् प्रत्यये सूत्रम इति पदं निष्पन्नम्। सीव्यते अनेन इति सूत्रम, शिबुधातुः स्ट्रन् प्रत्यये सूत्रम इति पदं निष्पन्नम्। सूचयति सूत्रयति वा सूत्रम, संक्षिप्तता लघुता स्पष्टता च भवति सूत्रस्य वैशिष्ट्यम्। सूत्रलक्षण विषये वायुपुराणे इत्थं लिखितम् अस्ति यत् अल्पाक्षरम् असंदिग्धं सारवत् विश्वतो मुखम् अस्तोभम् अनवद्यं च सूत्रम सूत्रविदो विदुः इति। सूत्रशब्देन अष्टाध्यायी एव तद एकदेशे तु योगव्यवहारः एव इति नागेशः वदति। संक्षिप्ततया संकेतशैल्या च विषयस्य प्रतिपादनाय सूत्रम् आवश्यकम्। न्यूनातिन्यून शब्दद्वारा अधिकाधिक भावस्य प्रकटनं भवति सूत्रस्य कार्यम्। सूत्रात्मकः प्रथमग्रन्थो भवति कल्पसूत्रम्। स्मृतौ वेदादि ग्रन्थेषु ये विषयाः सन्ति तेषां विषयाणां संक्षिप्तत्वेन उपस्थापनाय कल्पसूत्रं विरचितम्। एवं च सर्वप्रथमे इन्द्रेण व्याकरणसूत्राणि प्रणीतानि। यद्यपि व्याकरणशास्त्रस्य प्रथमः प्रवक्ता ब्रह्मा आसीत्, तदनन्तरं बृहस्पतिः। ब्रह्मा बृहस्पतये प्रवाच, बृहस्पतिः इन्द्राय इति प्रमाणं समुपलभ्यते। तथापि तत्र प्रतिपदपाठः एव आसीत्। सर्वप्रथमे इन्द्रेण व्याकरणसूत्राणि प्रणीतानि। प्रथमः व्याकरणविषयकः सूत्रात्मको ग्रन्थो अस्ति ऐन्द्रव्याकरणम्। परन्तु केवलं सूत्रद्वयम् उपलभ्यते ऐन्द्रव्याकरणस्य अधुना। अधुना समुपलब्धेषु व्याकरणेषु पाणिनिप्रणीतः सूत्रात्मकः
अष्टाध्यायी ग्रंथः सर्वांगपूर्णः। अधुना समुपलब्धेषु व्याकरणेषु पाणिनि प्रणीतः सूत्रात्मकः अष्टाध्यायी ग्रंथः सर्वांगपूर्णः। अत्र ग्रंथे लौकिक प्रयोगाणां सिद्धिनिमित्तं सूत्राणि सन्ति। वैदिक प्रयोगाणां साधुत्व विधानाय अपि पाणिनिना सूत्राणि प्रणीतानि। अत्र धातुपाठः वर्तते, गणपाठः वर्तते, उणादि सूत्राणि सन्ति। अतएव अयम् अष्टाध्यायी ग्रंथः सर्वांगपूर्णः इति विवेच्यते। सूत्रं षड्विधं भवति। यथा संज्ञा, परिभाषा, विधिः, नियमः, अतिदेशः, अधिकारश्च। परन्तु एतादृशं विभाजनं पाणिनिना न कृतं, किन्तु परवर्ती वैयाकरणाः संज्ञासूत्रमिदं परिभाषासूत्रम् इदम् इति निर्णीतवन्तः। वृद्धिरादैचिति सूत्रे भाष्ये अथ संज्ञा इति एवं प्रकृत्य वृद्ध्यादयः शब्दाः पठितव्याः। किं प्रयोजनं? संज्ञा संप्रत्ययार्थः इति पतंजलिना निगदितम्। अनेन ज्ञायते सूत्राणां विभाजनं पतंजलिना कृतं। पाणिनिना सूत्राणां लघुकरणं विहितं। सूत्राणां लघुकरणे पाणिनिना प्रत्याहारसूत्रैः महत्साहाय्यम् अवाप्तम्। अनुबन्धानां साहाय्येन अच हल प्रभृति प्रत्याहार निर्माणे महत्कौशलं प्रदर्शितं पाणिनिना। अष्टाध्यायी ग्रंथस्य प्रारंभे 14 माहेश्वर सूत्राणि वर्तन्ते। तेषु अयोनिति प्रथमं सूत्रं भवति। षड्विधेषु सूत्रेषु अयुण इत्यादि माहेश्वर सूत्राणां कस्मिन् सूत्रे अंतर्भावः इति जिज्ञासा भवति। अत्र विषये नागेशेन समाहितं यत् संज्ञासूत्रमिदम् इति। संज्ञासूत्रे संज्ञा वर्तते, संज्ञी च वर्तते। यथा आद्गुणः इति विधिसूत्रम् अस्ति, अदेङ्गुणः इति संज्ञासूत्रम् अस्ति। तर्हि अत्र संज्ञा भवति गुणः, संज्ञी भवति अदेङ्। संज्ञिनम् उद्दिश्य संज्ञा प्रवर्तते। अतएव आदौ संज्ञी, तदनन्तरं संज्ञा, एवं विधि वर्तते। अतः अत्र सूत्रे का संज्ञा कस् संज्ञी इति कथं ज्ञायेत? संज्ञा संज्ञी ज्ञानाय चत्वारि कारणानि पतंजलिना वृद्धिरादैच सूत्रे भाष्ये प्रदर्शितानि। तज्जथा यत्र तु अन्यतर लघु यत लघु सा संज्ञा इति। द्वितीयः हेतुः भवति अनाकृतिः संज्ञा आकृतिवन्तः संज्ञिनः। तृतीयः हेतुः आवर्तिनः संज्ञाः भवन्ति। चतुर्थः हेतुः पूर्वोच्चारितः संज्ञे परोच्चारिता संज्ञा इति।
परंतु अयूण सूत्रे संज्ञालक्षणं न संघटते। यतो हि यत् जानि चत्वारि कारणानि भाष्यकारेण उपस्थापितानि तानि कारणानि अत्र न संघटन्ते इति शंकायां नागेशः समाधत्ते यत् वृत्ति परिच्छेदकत्वेन अयूण सूत्रस्य संज्ञासूत्रत्वम्। अत्र संज्ञासूत्रत्वे हेतुः प्रदर्शितः नागेशेन वृत्ति परिच्छेदकत्वेन इति। वृत्ति परिच्छेदकत्वं नाम अनादिपदनिष्ठ शक्तिग्राहकत्वम् इति। अयूण सूत्रस्य कथं शक्तिग्राहकत्वम् अस्ति इति जिज्ञासायां नागेशेन प्रोक्तं यत् येषां क्रमबोधकत्वेपि आदिरन्त्येन इत्यनेन एकवाक्यतया शक्तिग्राहकत्वम्। अत्र क्रमवत्वेपि इति यत् पदं प्रयुक्तं तत्र क्रमशब्दः अर्स आद्य अजन्तत्वेन क्रमवत् अर्थपरः, तथा च क्रमवतां वर्णानां बोधकत्वे अपि इति अर्थः समागच्छति। आदिरन्त्येन सहेता इति सूत्रेण साकम् अयूण इत्यादि माहेश्वर सूत्राणाम् एकवाक्यता भवति इति नागेशेन उक्तम्। तत्र एकवाक्यता द्विविधा भवति, वाक्यैकवाक्यता पदैकवाक्यता च। का नाम वाक्यैकवाक्यता? उपजीव्य उपजीवक भावापन्न बोधजनकत्वं वाक्यैकवाक्यता। यथा संज्ञासूत्राणां वाक्यार्थबोधः उपजीव्यः, विधिवाक्यार्थबोधः उपजीवकः। अतः आदिरन्त्येन सहेता इति सूत्रेण सह अयूण सूत्रस्य वाक्यैकवाक्यतया अन्वयो भवति, न तु पदैकवाक्यतया इति नागेशस्याशयः। एकवाक्यता च कथं भवति? आदिः अन्त्येन सह इता इति पदम् अस्ति। आदिः नाम प्रथमः वर्णः अकारादिः, अन्त्येन चरमेन वर्णेन इता इत्संज्ञ सदृशेण नकारादिना सह समम् उच्चार्यमाणः निर्दिश्यमानः आद्यन्ताक्षिप्तानाम् आद्यन्ताक्षरेण आक्षिप्तानां मध्यगानां संज्ञा इत्यर्थः संपन्न। अर्थात आदिरन्त्येन सहेता इति सूत्रेण साकं यदा अर्थबोधः भवति तर्हि अयूण इत्यत्र आदिवर्णः भवति अकारः, अन्त्यः इत्संज्ञकवर्णः भवति णकारः, मिलित्वा तत्र अण् इति उच्चार्यते। अण् इति कथनेन आद्यन्ताक्षिप्तानां मध्यगानां संज्ञा भवति, अर्थात अ इ उ एतेषां त्रयाणां बोधः भवति। अर्थात अयूण इत्यादि माहेश्वर सूत्र घटक क्रमवत् वर्णबोधकत्वेपि शक्तिग्राहकत्वेन संज्ञा सूत्रत्वम् इति नागेशेन प्रतिपादितम्। एकवाक्यतात्वेन शक्तिं नियमयति। अयूण सूत्रस्य
संज्ञासूत्रत्वं नागेशेन प्रतिपादितं, किन्तु अस्य सूत्रस्य विधिसूत्रत्वम् अपि अस्ति इति विचारः आयाति। आदिरन्त्येन सहेता इति सूत्रेण साकं सुऔजसमौढ्सस् इत्यादि सूत्रस्य अन्वयः एकवाक्यतया भवति। अन्त्येन णकारेण सह उच्चार्यमाणम् आदिः यथा इतः पूर्वम् अस्माभिः कृतं तथैव अत्र आदिशब्दः सु, अन्त्यशब्दः प, अन्त्येन पकारेण सह उच्चार्यमाणम् आदिः सुप् शब्दः मध्यगानां स्वस्य च बोधकः। अतएव सुपीति कथनेन सु औ जस् अम औट् सस् इत्यादीनां सर्वेषां प्रत्ययानां बोधः भवति। तेन शक्तिग्राहकत्वेन सुप् इति संज्ञा वा सु औजस् इति सूत्रस्य संज्ञासूत्रत्वं साधितम्। किन्तु सुवादीनां साक्षात् विधायकत्वेन विधिसूत्रत्वम् अपि अस्य अस्ति। सर्वेषां साधूनां वर्णानां ज्ञानं यथा स्यात् तदर्थम् इत्संज्ञक णकारादिना प्रत्याहार माध्यमेन सूत्र निर्माणे प्रयोग साधने च लाघवाय अयूण इत्यादि सूत्रस्य उपदेशः कृतः। एतेन अकारः साधुः, इकारः साधुः, उकारः साधुः इत्यादि क्रमेण अयूण इत्यादीनां विधिसूत्रत्वम् अपि सूचितम्। अयूण इत्यत्र संहिता कथं न भवति इति प्रश्नः आयाति। अयूण इति सूत्रे अकारः वर्तते, इकारः वर्तते। अकार इकारयोः स्थाने आद्गुणः इति सूत्रेण गुणे एकारः प्राप्नोति। ततः एकारः वर्तते, तदनन्तरम् उकारः। अतएव येचो यवायावः इति सूत्रेण अयादेशः प्राप्नोति। एवं प्रकारेण यथा प्राप्तं संधिकार्यं कथं न कृतम् इति शंका आयाति। येषु संहितायाः अविवक्षया न संहिता कार्यम् इति नागेशः समाधत्ते। अर्थात परः सन्निकर्ष संहिता इति सूत्रेण संकेतितायाः संहितायाः विधाने वक्तुः इच्छा नासीत्। अविवक्षणात् नाम वक्तुम् इच्छायाः अविषयत्वात् अत्र संधिकार्यं कर्तुम् आचार्यस्य इच्छा नासीत्। संधि अभाव विषये कयटः अन्यत् कारणं ददाति। तस्य कयटस्य मतं विचार्यते। अयूण इत्यादि सूत्रेषु स्वरसन्धिः न प्रवर्तते। वर्ण उपदेश काले अजादि संज्ञानाम् अनिष्पादनात् इति कयटेन उक्तम्। अस्य व्याख्यानावसरे रत्नकोशकारः उपजीव्य विरोधात् संधिर्न इति अर्थकेन कयटवचनं व्याख्यातवान्। अतएव
नागेशः शेखरे लिखति उपजीव्य विरोधात् संधिर्न इति तन्न। अस्य अयमाशयो यत् उपजीवयितुं योग्यः उपजीव्यः कर्मणि अर्थे यत् प्रत्ययः उपजीवयति इति उपजीवकः उपजीव्यः पुत्रः उपजीवकः पिता जन्यः जनकस्य पाल्यः पालकस्य हननं कुर्यात् इति भावः इति उपजीव्य विरोधः। पितुः उत्पन्नः पुत्रः पितरं न हन्यात् इति न्यायः वर्तते। अर्थात् उपजीवयितुः विनाशं न कुर्यात्। अतएव अत्र उपजीव्य विरोधात् संधि न भवति इति कयटेन प्रतिपादितम्। कथम अत्र उपजीव्य विरोधः भवति इति जिज्ञासायाम् आदिरन्तेन सहेता इति सूत्रेण यदा अनादिसंज्ञाः विधीयन्ते तदा अभिकृते अकारे इकारे उकारादौ च शक्तिः गृहीता तच्च आद्गुणः इत्यादि सूत्रेण संधिकार्ये कर्तव्ये स्व उपजीव्यस्य अयि उकार रूपस्य अभिकृतस्य विनाशो भविष्यति। अतः उपजीव्य विरोधात् संधि कार्यं न कृतम् इति नागेशेन यत् शेखरे उक्तं तत्तु कयटस्य मतं न तु नागेशस्य। आदिरन्तेन सहेता इति सूत्रेण बोधितानां संज्ञानां ज्ञान समये अजादि पदार्थ ज्ञानं न जातम्। अतः अच पदार्थ ज्ञानाभावात् आद्गुणः इति सूत्रस्य अर्थनिष्पत्तिः न संभवति। अजादि पद शक्तिः आदिरन्तेन इति सूत्रेण अभिकृत रूपेण अकारादौ शक्तिः गृहीता। ततः आद्गुणः इत्यस्य प्रवृतौ संधिकृते तेषाम् अविकृतत्वं विनश्यति। अतः उपजीव्य उपजीवक भाव विरोधः स्यात्। गुणादि कार्ये कृते अविकृत रूपस्य श्रवणं न भवति। अतः संधि कार्यं न कृतम्। संहितायाः विवक्षाधीनत्वम् इति नियमः वर्तते। संहितैकपदे नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्ष्यते। एकपदे धातूपसर्गयोः समासस्थले च संहिता नित्या भवति। अत्र संहिता न विवक्षाधीना, केवलं वाक्ये सा विवक्षाधीना। एकतिं वाक्यम् इति वाक्यलक्षणं वार्तिककृता कात्यायनेन प्रदर्शितम्। अयुणित्यत्र तिङन्तपदाभावात् कथं वाक्यत्वम् इति शंका न करणीया। यतोहि प्रत्येकं सूत्रम् एकम् एकं वाक्यं भवति। अधुना कयट्टमतस्य खण्डनं नागेशेन विहितम्। उपजीव्य विरोधात् संधिर्न इति कयटस्य समाधानं नागेशाय न रोचते। नागेशमते अत्र उपजीव्य विरोध नास्ति। यतोहि पूर्वम् आदिरन्तेन इति सूत्रेण अकारादिचन्त समुदाय घटकवर्णेषु बोधितायाः शक्तेः अविकृतत्व रूपम् उपजीव्यमेव नास्ति।
अतः संधिकार्येण कथम उपजीव्य विरोध आपद्यते शक्तिग्रह बेलायां विकृत अविकृतत्वयोः विचारः एव न कुत्रापि विहितः एवं च संधिकार्ये कृते अच्पदस्य अन्यार्थः नैव बोधितः। यदि संधिकार्यं क्रियते तर्हि संदेहो भविष्यति। अतः संदेहवारणाय संधिकार्यं नैव कृतम् इत्यपि वक्तुं न शक्यते। यतो हि व्याख्यानतो विशेषप्रतिपत्तिः न हि संदेहात् अलक्ष्यणम् इति परिभाषा वर्तते। अनया परिभाषया सत्यपि संदेहे भाष्यकारादि व्याख्यानेन निर्णेतुं शक्यते। वर्णेभ्यः कथं न विभक्ति उत्पत्तिः इति शंकायाति। यतो हि अयूण इत्यादिषु सूत्रेषु प्रत्येकं वर्णः अर्थवान् भवति। भाष्येपि अर्थवन्तो वर्णाः इति प्रोक्तम्। अर्थवत्वात् अर्थवतधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञा भवति। एवञ्च ज्ञप्रातिपदिकात् इति सूत्रेण सर्वेभ्यः वर्णेभ्यः सुबुत्पत्तिः स्यात् इति शंका जागर्ति। अस्याः शंकायाः समाधानं नागेशेन कृतम्। वर्णेभ्यो विभक्ति उत्पत्तिः न भवति इत्यत्र हेतुद्वयं नागेशेन प्रदत्तम्। अनुकरणत्वेन श्रौत्रत्वात् च इति। अर्थात अयूण इत्यादीनि 14 सूत्राणि श्रुतेः अनुकरणं भवति। तत्र अनुकार्य अनुकरणयोः अभेद विवक्षा इति एकः पक्षः, भेद विवक्षा इति अपरः पक्षः। अत्र अभेद विवक्षा पक्षे अनुकरणेन अनुकार्यस्य सादृश्य संबंधेन अर्थस्य उपस्थितिः भवति। किन्तु शक्ति लक्षण अन्यतर ज्ञानाधीन उपस्थित्या अर्थबोधजनकस्य एव अर्थवत्पदेन ग्रहणं भवति। अतएव प्रौढ़मनोरमायां अर्थवत् सूत्रे वृत्तिमत्वम् अर्थवत्वम् इति उक्तम् अस्ति। वृत्तिश्च द्विधा शक्तिः लक्षणा च इति तत्रैव लिखितम् अस्ति। अतएव यत्र शक्त्या अर्थस्य उपस्थितिः भवति, लक्षणया वा अर्थस्य उपस्थितिः भवति, व्यञ्जनया वा अर्थस्य उपस्थितिः भवति, तत्रैव अर्थवत्वम् अस्ति। एवं च तत्र प्रातिपदिक संज्ञा स्यात्, अन्यथा प्रातिपदिक संज्ञा नैव स्यात् इति आशयः। अत्र तु सादृश्य संबंधेन अर्थस्य उपस्थितिः भवति। अतः अत्र तादृशार्थस्य अर्थवत्वस्य अभावात् प्रातिपदिकत्वं न सिद्ध्यति। प्रातिपदिकत्वाभावे विभक्ति उत्पत्तेः शंका एव नास्ति। परंतु अनुकार्य अनुकरणयोः भेद विवक्षा पक्षे अनुकार्य निरूपितायाः शक्तेः अनुकरणे स्वीकारात् शक्त्या अर्थस्य उपस्थितिः भवति। अतः अत्र अर्थवत्वम् अस्ति। अर्थवत्वात् प्रातिपदिकत्वं समागतम्। प्रातिपदिकत्वे सति विभक्ति उत्पत्ति स्यात्। अतः वर्णेभ्यः विभक्ति उत्पत्तिः स्यात् इति पुनरपि प्रश्नः आयाति। अतएव श्रौत्रत्वात् विभक्तिः नोत्पद्यते इति नागेशेन द्वितीयं समाधानं प्रदत्तं। सूत्राणाम् इदं श्रौत्रम्। पाणिनीय सूत्राणां
मूलम उपकारकम वा भवति छंदः अतएव सौत्रम। अतः सौत्रत्वात् छंदसत्वात् विभक्ति ही नोपपद्यते। जतो हि छंदोवत् सूत्राणि भवन्ति इति प्रवादो अस्ति। यथा वेदे सर्वे विधयः विकल्पेन भवन्ति तथैव सूत्रेपि। अतएव अत्र विभक्ति उत्पत्तिः नैव कृता। पुनरपि प्रश्नः आगच्छति, वर्णेभ्यः कारप्रत्ययः कथं न भवति? अस्य प्रश्नस्य समाधानं नागेशेन कृतम्। अयोन् इत्यादौ प्रत्येकस्मात् वर्णात् कारः इति वार्तिकेन कारप्रत्ययः प्राप्नोति। एकाक्षरबोधनाय सर्वत्र कारप्रत्ययान्तः व्यवह्रियते, यथा अकारः इकारः उकारः इति। परन्तु अयूण इत्यादौ कथं कारप्रत्ययः न प्रयुक्तः, अर्थात् अकारः इकारः उकारः न इति कथं न स्यात् इति शंका समुदेति। वस्तुतः बहुलग्रहणात् अत्र कारप्रत्ययो न विहितः, किन्तु वर्णात् कारः इति वार्तिके बहुलग्रहणं नास्ति। कथं समाधानं दत्तं बहुलग्रहणात् इति? किन्तु रोगाख्यायाम् अण्बुल् बहुलम् इति सूत्रे वर्णात् कारः इति वार्तिकं रातिफ इति वार्तिकं पठितम्। अतएव रोगाख्यायाम् अण्बुल् बहुलम् इति सूत्रात् बहुलपदम् अनुवर्तते। क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः क्वचित् विभाषा क्वचित् अन्यदेव विधे विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति। इत्थं चतुर्विधः स्वभावः बाहुलकस्य वर्णितः। अत्र तु अप्रवृत्ति स्वभावात् वर्णेभ्यः कारप्रत्ययो न प्रवर्तते। इत्थम् अयोन् सूत्रस्य विचारः संपन्नः। अन्ते च निष्कर्षः उपस्थाप्यते। सूत्रं षड्विधं भवति। तेषु अयोन् इत्यस्य संज्ञासूत्रे अंतर्भावो भवति। शक्तिग्राहकत्वेन अयोन् सूत्रस्य संज्ञासूत्रत्वम्, अयोन् सूत्रस्य विधिसूत्रत्वम् अपि इति केचन सम्पादयन्ति। पदैकवाक्यता वाक्यैकवाक्यता भेदेन एकवाक्यता द्विविधा भवति। आदिरन्त्येन सहेता सूत्रेण सह अयोन् इत्यस्य वाक्यैकवाक्यता भवति। अविवक्षणात् अयोन् इत्यत्र संधिकार्यं न जातम्। वाक्ये संहिता विवक्षाधीना भवति, अन्यत्र तो संहिता नित्या। यथा एकपदे धातुपसर्गयोः समासे संहिता नित्या। कयटमते उपजीव्य विरोधात् संधि न भवति, किंतु एतन्मतं नागेशेन खंडितम्। अनुकार्य अनुकरणयोः अभेद विवक्षा पक्षे अनुकरणत्वात् वर्णेभ्यो विभक्ति नोत्पद्यते। अभेद विवक्षा पक्षे सादृश्य संबंधेन अर्थस्य उपस्थिति भवति। भेद विवक्षा पक्षे शक्त्या अर्थस्य उपस्थिति भवति। सौत्रत्वात् वा वर्णेभ्यो विभक्ति नोत्पद्यते। छंदवत् सूत्राणि भवन्ति। छंदसत्वात् विकल्पेन कार्यं भवति। वर्णात् कारः इति वार्तिकेन प्रत्येकस्मात् वर्णात्
कारप्रत्ययः प्राप्तः परन्तु बहुलग्रहणात् कारप्रत्ययो न प्रयुक्तः इति विचारः।